अरुणकमलसंस्थावर्णा करकमलदृतेशाम्बुजाता मणिमुकुटविचित्रा लङ्कृती पद्ममाला भवतु भुवनमाता सततं श्रीश्रियनः हरि ओं हिरण्यवर्णा हरिणीं सुवर्णरजसहस्रजाम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मी अनपदामिनीं लस्यां हिरण्यं विन्देयं कामश्वं पुरुषानम् अश्वपूर्वा रथमद्या प्रबोधिनी श्रियं देवी श्रीमा श्रीमादेवीर्तुशताम्

मद्गिरीनीं शरणमहं प्रपद्ये अलक्ष्मी मे नश्यतां पामृणे आदित्यवर्णे तपसो विजातो वनस्पति सवृक्षोतबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च भार्या अलक्ष्मीः पूरयितु मां देव सकीर्तिश्च मणिना सह प्रादुर्भूतो स्मरा श्रेस्मिं कीर्ति मृत्युं तथाकुमे शूर्तिपासामनां देशाः अलकविम नाचयाम्यहं बहुतीम समरुद्धिं च सर्वान् निर्भूतमेकुआत गंध पारादुर्शां नित्यकुश्राम करिषेम ईश्वरिं सर्वभूतानां धामि ओपवेशीयं मनसत्काममभूतिम वाच सत्यम शिवमहि पशूनां रूपमन्यस्य मयि श्रीशै प्रजाभूतां मयि संभव कर्द श्रियं कुले मातरं पद्ममालिनी चिकलीलवस मे कुले निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्कर्णीं पुष्टिं पिङ्गलां पद्ममालिनीम्

धनम् अग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वो धनमश्विना वैनतेयसौमं पिब सोमं पिबतु रुद्रः सोमं धनस्य सोमिनो मैकं ददातु सोमिनः न करो दो न जमत सरय न लोहो ना शुभा मति भवंती कुत पुन्यानां भक्तानां श्री सूक्तं जपेतो सरदिजदिले सर्वज्ञस्य नवलतरं कुशगंधमान्य शोभे भगवती हरि वंदवे मनोन्ने त्रिभुवन भूति परीप्रसीदमय